ॐ श्रीमद्भगवद्गीता चतुर्दशोऽध्यायः गुणत्रयविभागयोगः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानम् उपाश्रित्य मम स्वाधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यदन्ति च स मम योनिर्महद्ब्रह्मा तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्मा महद्योनिः अहं बीजप्रदः पदपिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययं तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखं सङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तनु स्वज्ञानजं विद्धि मोहनं सर्वदेहिना प्रमाद आलस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयन्ति रजः कर्मणि भारत ज्ञानमावृत्य तु तनुः प्रमादे सञ्जयत्युत रजस्तमश्च अभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तदा सर्वद्वारेषु देहेऽस्मिन् प्रकाशः उपजायते ज्ञानं यदा तदा विद्या विवृद्धं सत्त्वमित्युत लोभः प्रवृत्ति आरम्भः कर्मणामसमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते निवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिविपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रलीनस्तमपि मूढयोनिषु जायते कर्मणा सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो अज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जगन्या गुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यः गुणेभ्यः कर्तारं यदा दृष्ट्या अनुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावो सोऽधिगच्छति गुणानेता अतीत्यात्रीन् देही देहसमुद्भवान् जन्ममृत्यु जरा दुःखैः विमुक्तो अमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः श्रीगुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणा अतिवर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव नाद्वेष्टि सम्प्रवृत्तानि नानिवृत्तानि काङ्क्षति उदासीना अवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्ते इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्च काञ्चन तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्तसंस्तुतिः मानावमानयोस्तुल्यः तुल्यमित्राणि पक्षयो सर्वारम्भा परित्यागी गुणातीता सा उच्यते मां चायो व्यभिचारेण भक्तियोगेन सेवते सा गुणाः समतीतैत्यान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहो अमृतस्य च शाश्वतस्य च धर्मस्य सुखस्य क्रान्तिकस्य च इति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः सम्पूर्णं। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। हरिः ओं तत्सत्।